राधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। शरणागतदीनार्थ परित्राणपरायणे सर्वशास्त्रे हरे देवी नारायणी नमोऽस्तुते। अखण्डमण्डलाकारं व्यक्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। गुरु ब्रह्मा गुरु विष्णु गुरुदेवा महेश्वर गुरुदेव परं ब्रह्म तस्मै श्रीगुरवे नमः। आकाशात् तोयं यथा गच्छति सागर सर्वदेवा नमस्कारं केशवं प्रति गच्छति। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतो क्लेशनाशाय गोविन्दाय नमो नमः। पापहं पापकर्माहं पापदमा पापसम्भव त्राहि मां पुण्डरीकाक्षं सर्वपापो हरो हरि।